मैं अमित सामवेदी आप सभी का संस्कृत गंगा दारागंज प्रयागराज में स्वागत एवं अभिनंदन करता हूं। तो आज हम सभी पुनः संस्कृत संभाषण की कक्षा में उपस्थित हुए हैं और हम सभी ध्येय मंत्र का उच्चारण करते हुए कक्षा की ओर चलेंगे। तो सर्वप्रथम आपकी स्क्रीन में ध्येय मंत्र है, ठीक है। तो पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानं आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। तो सर्वप्रथम प्रतिदिन की तरह आज भी हम लोग पुनः स्मरण की ओर चलेंगे और हम लोगों ने पूर्व में क्या देखा? भवान, भवन्तः, भवती, भवत्यः, अहम, वयम। तो यदि पुल्लिंग में प्रयोग करें तो भवान बालकः, तो बहुवचन में क्या होगा? भवन्तः बालकाः। भवान गायकः, भवन्तः गायकाः। भवान अध्यापकः। वहीं अगर स्त्रीलिंग में आए तो भवान, भवती लेखिका, भवत्यः लेखिकाः। भवती गायिका, भवत्यः गायिकाः। भवती अध्यापिका, भवत्यः अध्यापिकाः। भवती जननी, भवत्यः जनन्यः। भवती लेखनी, भवत्यः लेखन्यः। हाँ, भवत्यः लेखन्यः। ये हम लोगों ने स्त्रीलिंग में सीखा, ठीक है। और अपने लिए अर्थात उत्तम पुरुष में हम लोगों ने क्या सीखा? अहम वयम, अहम बालकः वयम बालकाः। अहम धीरः वयम धीराः। अहम भक्तः वयम, अहम लेखकः वयम। तो ये हम लोगों ने अहम वयम सीखा। अर्थात वयम हम दोनों में प्रयोग कर सकते हैं, चाहे वो स्त्रीलिंग हो और चाहे वो पुल्लिंग हो। अहम बालिका वयम बालिकाः। अहम गायिका वयम गायिकाः। गायकः वयम गायकाः। दोनों में हम प्रयोग कर सकते हैं, ठीक है। तो यहाँ अभी हम लोगों ने पूर्व स्मरण किया, अभी बिना विलंब किए यहाँ देखिए आपकी स्क्रीन में है, क्या है? अस्ति संति। अस्ति का तो हम लोगों ने पूर्व में प्रयोग किया है। किम किम अस्ति, क्या क्या है? हाँ, लेखनी अस्ति, उत्पीठिका अस्ति, दूरवाणी अस्ति, आसन्दः अस्ति, प्रेम महोदयः अस्ति, रवींद्र महोदयः अस्ति, पुनः इंदु महोदया अस्ति, प्रियंका महोदया अस्ति, प्रियंका महोदया अस्ति, सुलोचना महोदया अस्ति एवं अस्ति अस्ति। हाँ, अद्य वयं सन्ति प्रयोगं कुर्मः। अस्ति एक वचनम, सन्ति बहुवचनम। आप स्क्रीन में अपने देख सकते हैं सन्ति प्रयोगः। अस्तु किमस्ति? सन्ति प्रयोगः। अग्रे पश्यन्तु। चित्राणि सन्ति, आपके सम्मुख चित्राणि हैं। हाँ, चित्र हैं। पश्यन्तु सैनिकः, सैनिकः सन्ति। हाँ, सैनिकः सन्ति। हाँ, पुनः पश्यन्तु। तो सैनिकः अस्ति, सैनिकाः सन्ति। एक वचन में सैनिकः अस्ति, सैनिकाः सन्ति, ठीक है। अभी यहाँ देखिए गायकः, गायकः, हाँ, गायकः अस्ति, गायकाः हाँ सन्ति, गायकाः सन्ति, सम्यक्। पुनः नर्तकाः, नर्तकः अस्ति, नर्तकाः सन्ति। पुनः आसन्दः अस्ति, आसन्दाः सन्ति। चषकाः सन्ति, चषकाः सन्ति। स्यूताः सन्ति। पुनः चिकित्सकाः सन्ति, वृक्षाः सन्ति। सम्यक् पूर्णं वदन्तु वाक्यं। हाँ, वृक्षाः सन्ति। हाँ, अग्रे पश्यन्तु। एवमेव अग्रे अत्र पश्यन्तु।
हाँ, अत्र पश्यन्तु महिलाः, सम्यक्, अथवा अथवा गायिकाः, गायिकाः सन्ति, सम्यक्। पुनः पश्यन्तु अत्र देशभक्ता, वयं हाँ देवीमपि वयं वक्तुं शक्नुमः, देवी देव्यः, देव्यः सन्ति, अथवा देशभक्ता देशभक्ताः सन्ति। अत्र पश्यन्तु अभियान्त्रिकी, एकवचनमस्ति, अभियान्त्रिकी अस्ति, अभियान्त्रिक्यः अभियान्त्रिक्यः सन्ति। अत्र पश्यन्तु बालिका, बालिका अस्ति, अथवा छात्रा, छात्रा अस्ति, छात्राः सन्ति, हाँ छात्राः सन्ति। स्थालिकाः सन्ति, स्थालिकाः सन्ति। ये सुगंधित वर्तिका है। अगरबत्ती को हम क्या कहते हैं? सुगंधित वर्तिका। तो सुगंधित वर्तिकाः सन्ति, छुरिकाः सन्ति, इष्टिकाः सन्ति, इष्टिकाः सन्ति। स्पष्टं स्पष्टं वा सर्वेभ्यः? तो अत्र पश्यन्तु अग्रे, देवी देव्यः सन्ति, नर्तक्यः सन्ति, पुत्र्यः सन्ति, द्रोण्यः सन्ति, द्रोण्यः सन्ति, पुनः जनन्यः सन्ति, हाँ जनन्यः सन्ति, कूप्यः सन्ति, हाँ वेलन्यः वेलन्यः सन्ति, सम्यक्। घटी अस्ति, घट्यः सन्ति, घट्यः सन्ति, सम्यक् स्पष्टम अस्ति? हाँ, तो यहाँ आप लोगों ने देखा। अब यहाँ देखिए, सैनिकः अस्ति, सैनिकाः सन्ति, सम्यक् स्पष्टता भवति। यहाँ देखिए हमने तीर का निशान भी लगा दिया कि आप सभी समझ जाएं। सैनिकः अस्ति, सैनिकाः सन्ति, सम्यक्। हाँ, इदानीं पश्यन्तु चिकित्सकः, चिकित्सकः अस्ति, हाँ चिकित्सकाः सन्ति, चिकित्सकाः सन्ति, हाँ कः अस्ति? के सन्ति? हाँ के सन्ति। प्रश्नः किं भविष्यति? के, हाँ के सन्ति? हाँ चिकित्सकाः सन्ति, सम्यक्। अग्रे पश्यन्तु, शिक्षकः, शिक्षकः अस्ति, कः अस्ति? इदानीं शिक्षकाः सन्ति, के सन्ति? हाँ शिक्षकाः सन्ति। अग्रे पश्यन्तु, वृक्षः, हाँ वृक्षः अस्ति, कः अस्ति? पुनः वृक्षाः सन्ति, हाँ वृक्षाः सन्ति, के सन्ति? अग्रे पश्यन्तु, स्यूतः अस्ति, कः अस्ति? पुनः स्यूताः सन्ति, काः? पुनः के सन्ति? हाँ स्यूताः सन्ति। पुनः पश्यन्तु, शिक्षिका अस्ति, का अस्ति? हाँ शिक्षिकाः सन्ति, काः सन्ति? अब यहाँ देखिए पूरा प्रश्न बदल गया, काः, क्यों? क्योंकि स्त्रीलिंग में अभी हम आ गए। हाँ तो काः सन्ति? हाँ शिक्षिकाः सन्ति। अग्रे पश्यन्तु, छात्रा अस्ति, का अस्ति? छात्राः सन्ति, काः सन्ति? हाँ छात्राः सन्ति। पुनः पश्यन्तु, माला, माला अस्ति, हाँ माला अस्ति, का अस्ति? मालाः सन्ति, हाँ आपके ये देखिए इधर लिखा हो मालाः सन्ति, काः सन्ति? हाँ मालाः सन्ति। अग्रे पश्यन्तु, कपाटिका अस्ति, कपाटिका अस्ति, का अस्ति? पुनः कपाटिकाः सन्ति, हाँ काः सन्ति? हाँ ऐसे जब हम बोलते हैं ना काः सन्ति, तो ऐसे लग रहा है कि का हसन्ति, का हसन्ति ये आ रहा है तो काः सन्ति? कपाटिकाः सन्ति। फिर यहाँ देखिए, जननी अस्ति, जननी अस्ति, का अस्ति? जननी अस्ति। अब फिर क्या है? जनन्यः सन्ति, हाँ जनन्यः सन्ति, काः सन्ति? हाँ जनन्यः सन्ति। अग्रे पश्यन्तु, पुत्री अस्ति, हाँ पुत्री अस्ति, पुत्र्यः सन्ति, काः सन्ति? हाँ पुनः पुष्पम अस्ति, पुष्पम अस्ति, पुष्पाणि सन्ति, हाँ
किमस्ति पुष्पमस्ति किं सन्ति अत्र भविष्यति कानि सन्ति कानि सन्ति पुष्पाणि सन्ति। अग्रे पश्यन्तु उपनेत्रम् अस्ति किमस्ति उपनेत्राणि सन्ति कानि सन्ति आम् उपनेत्राणि सन्ति। अग्रे पश्यन्तु कंकतम् अस्ति किमस्ति पुनः कंकतानि सन्ति कंकतानि सन्ति कानि सन्ति आम् कंकतानि सन्ति। अत्र अस्ति गृहम् सम्यक् गृहम् अस्ति किमस्ति गृहाणि सन्ति कानि सन्ति आम् गृहाणि सन्ति सम्यक्। इदानीम् अग्रे पश्यन्तु दूरदर्शनम् दूरदर्शनम् अस्ति किमस्ति पुनः दूरदर्शनानि सन्ति कानि सन्ति आम् दूरदर्शनानि सन्ति सम्यक्। इदानीम् अभ्यासः किञ्चित् अहं बहुवचनं वदामि भवन्तः सन्ति प्रयोगं कृत्वा पूर्णं वाक्यं वदन्तु। अध्यापकाः सन्ति अहम् अध्यापकाः वदामि भवन्तः सन्ति प्रयोगं कुर्वन्तु अध्यापकाः सन्ति। एवं लेखकाः शिक्षकाः पर्वताः प्रबन्धकाः आचार्याः लेखकाः गायिकाः अध्यापिकाः गायिकाः सैनिकाः पाचिकाः वस्त्राणि लेखन्यः पुनः आरक्षिकाः आरक्षिकाः सन्ति करवस्त्राणि यानानि गृहाणि रेलयानानि पुनः चित्राणि पत्राणि पुस्तकानि प्रकोष्ठाः मार्गाः सन्ति छात्राः सन्ति जनाः सन्ति लेखिकाः सन्ति। तो ये हम लोगों ने सन्ति का प्रयोग किया। तो यत्र बहुवचनम और वो हैं बहुत सारे लोग हैं तो वहां क्या प्रयोग करना है सन्ति का प्रयोग करना है। स्पष्ट है। तो अस्ति और सन्ति आज हम लोगों ने प्रयोग किया। ठीक है। मुझे ऐसा लगता है जितना अधिक आप सन्ति का प्रयोग करेंगे जहां आपको लगे बहुवचन है अध्यापकाः सन्ति ऐसे प्रयोग करना। ते अध्यापकाः सन्ति ते के साथ प्रयोग करिए। सः अध्यापकः अस्ति ते अध्यापकाः सन्ति अध्यापकाः सन्ति। पुनः एते गायकाः सन्ति एते छात्राः सन्ति। सन्ति का फिर आप भाषा में जब प्रयोग करेंगे तो बहुत सारे हो सकते हैं। लेखकाः सन्ति फलानि सन्ति तो अलग अलग फिर आप प्रयोग कर सकते हैं। वानराः सन्ति वानराः वानराः सन्ति। ठीक है। तो आज हम लोगों ने सन्ति देखा और आशा है आप सभी को ये सन्ति जो बिंदु था अस्ति और सन्ति आप सभी को समझ में आया होगा। और आज के लिए इतना ही। शांति मंत्र कृत्वा शांति मंत्र करके हम लोग कक्षा का विराम करेंगे। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राण्य पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। पुनः धन्यवादः पुनर्मिलामः। सर्वेभ्यः नमः संस्कृताय।